अथ श्री व्यासकृतं पितृस्तोत्रम्। जाबालिरुवाच गुरुन्वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामह ससुरो मातुलश्चैव तथा मातामह स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा। पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धसित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति। यन्नातु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितम्। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपो होम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति। जाबालिरुवाच गुरुन्वद महाभागा वेदव्यास जगद्गुरो गुरूणान्तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामह
ससुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठानि यश्वशा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महाद्गुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचिद्गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धसित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः ससुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठानि यश्वशा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महाद्गुरुः
पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धस्युक्त्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं शतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति जाबालिरुवाच गुरुन्वद महाभागा वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः ससुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठानि यश्वशा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्
करोति सर्वदेवेषां पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धसित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोति संशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टावपितरं शतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति जाबालिरुवाच गुरुन्वद महाभागा वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः ससुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठानि जश्वशा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्य यः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धसित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु
कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितम्। नाभिपद्मोद्भवो येन तुष्टावपितरं शतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति। जाबालिरुवाच गुरुन् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः ससुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्य यः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धसित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रम् विष्णवे ब्रह्मणोदितम्। नाभिपद्मोद्भवो येन तुष्टावपितरं शतम्। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च
सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादियस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति जाबालिरुवाच गुरुन्वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः ससुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठानि जश्वशा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित् करोति सर्वदेवेषां पितरं चानुतप्ययः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिविफलं तत्र दग्धसित्युक्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन
लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति। जाबालिरुवाच गुरुन् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः ससुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा। पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धसित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति। यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटि गुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदासुतोषाय शिवरूपाय ते नमः। तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नान तपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं
तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति। जाबालिरुवाच गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः ससुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठानि जश्वशा। पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरं चानुतप्य यः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धसित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदति। यन्नातु पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। अपराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि
यः स्तौति पितरं सुतः शध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति। जाबालिरुवाच गुरुन् वद महाभागा वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः ससुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजश्वशा। पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद्दृष्टो न तस्य कस्यचित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यानानि कानिचित्। करोति सर्वदेवेषां पितरं चानुतप्ययः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं। जपादिविफलं तत्र दग्धसित्युक्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि सत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावशीदति। यन्नातु पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोति संशयम्। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपद्मोद्भवो येन तुष्टाव पितरं शतं। ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदाशुतोषाय शिवरूपाय ते नमः। तापराधशमने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरुस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रमाणस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञातादिवाञ्छितं। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः शध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यर्थार्हति।